शीर्षस्तरीयनेतुः मुख्तार अंसारी इत्येतस्य कारागृहे मृत्युः। उत्तरप्रदेशे सञ्चेतना प्रसारितं गता। मऊ आजमगढ़ गाजीपुरेषु समेधिता सुरक्षा व्यवस्था। अद्य भविष्यति पार्थिवशरीर परीक्षणम्। दिल्ल्याः उपराज्यपालः कंगना रनौत इत्येतां विरुध्य सुप्रिया श्रीनेत इत्येतस्याः टिप्पणी प्रकरणे दिल्ल्यारक्षिभिः याचितं प्रतिवेदनम्। भाजपेति दलनेत्री बांसुरी स्वराजः पञ्जीकृतवती आसीत् प्रतिदेवनाम्। डीएमके एडीएमके इति दलेन तमिलनाडुराज्यस्य भाजपेति दलाध्यक्षस्य अन्नामलाई इत्येतस्य नामाङ्कन निरस्तीकरणम् अभियाचितम्। अनुचितरीत्या नामाङ्कन प्रपूरणस्य अस्ति आरोपः। भाजपेति दलेन कथितम् अन्नामलाई इत्यनेन नामाङ्कन पत्रद्वयं प्रपूरितमस्ति। निशीथे जातं जेपी नड्डा इत्यस्य उपस्थित्याम् उपवेशनम्। ओडिशा पंजाब राज्यार्थं प्रत्याशिनाम् उद्घोषणा। बिहार महासंयुत्याम् आसन संविभाजने सहमतिः जाता। अद्य द्विप्रहरे 12 वादनं यावत् भवेत् औपचारिकी घोषणा। कांग्रेस दलार्थं 9 आसनानि दातुं सिद्धमस्ति आरजेडीति दलम्। बाल्टिमोर सेतोः पुनर्निर्माणार्थं संयुक्तराज्य अमेरिकीयं प्रशासनं मैरीलैंड इत्येतदर्थं प्रदत्तः $60 मिलियन मितः राशिः। संघीय सहायतया दत्तं साहाय्यम्। आईपीएल इति क्रिकेट क्रीडा प्रतियोगितायां राजस्थान रॉयल्स इत्येतेन दलेन डेल्ही कैपिटल्स इत्येतत् दलं 12 धावनाङ्कैः पराजितम्। अद्य रॉयल चैलेंजर्स बेंगलुरु इत्येतस्य दलस्य सामुख्यं कोलकाता नाइट राइडर्स इत्येतेन दलेन समं भवेत्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः। कारागृहे सञ्जातं मुख्तार अंसारी इत्येतस्य मृत्योः अनन्तरम् उत्तरप्रदेशस्य अनेकेषु स्थलेषु सुरक्षा व्यवस्था सुदृढीकृता अस्ति। अत्रान्तरे प्रदेशे सञ्चेतना अपि प्रवर्तिता अस्ति। आरक्षिभिः फिरोजाबाद स्थले सुरक्षां समेध्य पदसञ्चलनं समाचारितम् अस्ति। सममेव मुख्तार अंसारी इत्येतस्य गाजीपुर स्थितात् आवासात् बहिः अपि सुरक्षा सुदृढा कृता अस्ति। आरक्षि महानिदेशकः शलभ माथुरा उक्तवान् यत् मिथ्या भ्रम प्रसारणस्य अपाकरणार्थं प्रयासाः विधीयन्ते। ओडिशा राज्ये सत्तारूढस्य बीजू जनता इति दलस्य वरिष्ठः नेतुः अथ कटकस्थलतः सांसदस्य भर्तृहरि मेहताब इत्येतस्य भारतीय जनता पार्टी इति दले समावेशः सञ्जातः। सममेव चलचित्राभिनेता पूर्वसांसदः च सिद्धान्तः मोहपात्रा अथ पद्मश्री इति सम्मानेन सम्मानिता दमयन्ती बेसरा अपि भाजपेति दले समाविष्टवन्तौ। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः ह्यः मद्यनीतिगत भ्रष्टाचार प्रकरणे राउस एवेन्यू इत्याख्ये न्यायालये यदा नीयमानः आसीत् तदा सः उक्तवान् यत् तस्य प्रवर्तननिदेशालयीयं निगडनं राजनीतिकं षड्यन्त्रमस्ति अथ एतदर्थं जनाः उत्तरिष्यन्ति। ज्ञातव्यमस्ति यत् राउस एवेन्यू इत्याख्येन न्यायालयेन असौ साम्प्रतम् इतोपि 4 दिवसान् यावत् नाम एप्रिल मासस्य 1 दिनाङ्कं यावत् प्रवर्तननिदेशालयस्य निगडने एव स्थातुम् आदिष्टः अस्ति। सीएम सर, एलजी सेन की सरकार जो है वो जेल से नहीं चलेगी। What would you like to say on this? एलजी कह रहे सरकार जेल से नहीं चलेगी। ये पॉलिटिकल षड्यंत्र है, जनता इसका जवाब देगी। निगडनावधौ भूत्वा अपि दिल्ल्याः मुख्यमन्त्रित्वनिभालनम् आलक्ष्य उच्चन्यायालये विचाराय प्रवर्तितायाः याचिकायाः विषये न्यायालयेन उक्तं यत् यदि कस्यापि संवैधानिकसङ्कटस्य स्थितिः अस्ति तर्हि उपराज्यपालः राष्ट्रपतिः वा तदनुसारं निर्णयः कुर्यात् इति। न्यायालयेन याचिकाकर्ता पृष्टः यत् केजरीवालस्य निगडनावधौ तदीय मुख्यमन्त्रित्वनिभालने का बाध्यता यदर्थं त्यागपत्र याचना क्रियते। वस्तुतः एतस्मिन् विषये न्यायालयपक्षतः हस्तक्षेपस्य आवश्यकता नास्ति इति।
भाजपा इत्येतेन दलेन तावत् संवैधानिकसंस्थाः आहूताः यत्ताः एतस्मिन् विषये निर्णयं कुर्वन्तु इति। देशस्य 600तः अधिकाः अधिवक्तारः भारतस्य मुख्यन्यायाधीशं प्रति पत्रं लिखितवन्तः यत् ये अपि समूहाः न्यायपालिकायाः अखण्डतां न्यूनीकुर्वन्ति तेषां विरुद्धं कार्यजातम् आवश्यकमिति। अधिवक्तृसमूहानुसारेण न्यायिकपरिणामान् प्रभावयितुं ते समूहाः आपीडवर्धनपरां नीतिम् अनुचरन्तः सन्ति इति। अधिवक्तृसमूहानुसारेण तु एवं भूतं कृत्यं लोकतान्त्रिकसंरचनासु न्यायिकप्रक्रियासु च स्थापितं विश्वासं दूरीकुर्वत् अस्ति। वस्तुतः तदनुसारेण न्यायपालिकायाः विषये मिथ्याकथाः प्रचारिताः सन्ति यासाम् उद्देश्यं न्यायालयेषु जनविश्वासन्यूनीकरणम् अस्ति। न्यायपालिकायाः जायमानां निन्दाम् आलक्ष्य भारतीय जनता पार्टी इत्यस्य प्रवक्ता अथ उच्चतमन्यायालयस्य च अधिवक्ता गौरव भाटिया इत्यसौ विपक्षः वाचाप्रहरी अस्ति। तेन उक्तं यत् स्थितिः एषा चिन्ताकरी इति। प्रवर्तननिदेशालयेन पुनः एकवारं PMLA इत्येतस्य अन्तर्गतम् उत्तराखण्डस्य पूर्वमन्त्रिणम् अथ कांग्रेस दलीयं नेतारं हरक सिंह रावतम् आश्रित्य अधिसूचना एका प्रवर्तिता यदाधारेण एप्रिल मासस्य 2 दिनाङ्के परिपृच्छार्थम् असौ आहूतः अस्ति। कॉर्बेट नेशनल पार्क इत्यत्र अथ च वनविभागस्य भूमिषु अवैध स्वामित्वार्थं वृक्षाणाम् अवैध कर्तनार्थं च प्रवर्तननिदेशालयेन हरकसिंह रावत इत्येतस्मै अधिसूचना प्रवर्तिता अस्ति। परमसौ अधिसूचनाम् एतां न्यकृत्य प्रवर्तननिदेशालय समक्षं न उपस्थितः जातः। कांग्रेस दलं दिल्ल्युच्च न्यायालयात् बृहन् आघातः प्राप्तः। आयकर विभागेन आरब्धस्य कर पुनर्मूल्यांकन प्रक्रिया विरुद्धं कांग्रेस दलपक्षतः आवेदिताः याचिकाः दिल्ल्युच्च न्यायालयेन निरस्ताः। एताः याचिकाः 4 वर्षेभ्यः जायमानायाः आयकर पुनर्मूल्यांकन प्रक्रियायाः विरुद्धं न्यायालये आवेदिताः आसन्। पीलीभीततः लोकसभासन गत प्रत्याशित्वम् आलब्धः साम्प्रतिकः भाजपादलीयः सांसदः वरुण गान्धिः स्वसंसदीय क्षेत्रस्य निवासिनः आलक्ष्य पत्रं लिखितवान् अस्ति। तस्मिन् पत्रे सः पीलीभीतजनान् प्रति स्वभावनाः व्यक्तवान्। सः तस्मिन् पत्रे लिखितवान् यत् तस्य सांसदपदस्य कार्यकालः समाप्तिं याति, परन्तु सः स्वक्षेत्रार्थं पुत्रत्वेन कार्यं करिष्यति। सः लोकसेवाभावेन सामान्यजनानां स्वरोत्थापनरूपं कर्म सम्पादयितुं राजनीतिजगति आगतः अथ एतदर्थं जीवनपर्यन्तं सन्नद्धः अस्ति इति। तेन एतदपि लिखितं यत् तस्य गृहद्वाराणि पीलीभीतजनेभ्यः पूर्ववत् सर्वदा उद्घाटितानि स्थास्यन्ति इति। हिमाचल प्रदेशस्य मंडी लोकसभासनतः भाजपा प्रत्याशिन्याः कंगना रनौत इत्येतस्याः विषये स्वीया शोभनीय वक्तव्यकारणात् अधुना कांग्रेस दलीया प्रवक्त्री सुप्रिया श्रीनेत इत्यसौ विपत्तौ अस्ति। असौ साम्प्रतं सर्वत्र विरोधं सम्मुखीकरोति। स्वयं कांग्रेस दलेन अपि ताम् अभिलक्ष्य कठोर दृष्टिकोणं स्वीकृतम् अस्ति। लोकसभा निर्वाचनम् आलक्ष्य महाराजगंज क्षेत्रात् तावत् एतस्मिन् क्रमे तस्यै स्थानं न दत्तमस्ति। महाराष्ट्रस्य अमरावतीतः निवर्तमान सांसदपदासीना नवनीत राणा इत्यसौ आधिकारिकरीत्या भाजपा इत्येतस्मिन् दले सम्मिलिता जाता। नागपुरे आयोजिते दलप्रवेश प्रख्यापके कार्यक्रमे भाजपा प्रदेशाध्यक्षः चन्द्रशेखर बावनकुले इत्यसौ तस्याः स्वागतं विहितवान्। भाजपा इत्यत्र सम्मिलिता जाता नवनीत राणा इत्यसौ उक्तवती यत् असौ विगत 5 वर्षेभ्यः प्रधानमन्त्रिणः नरेन्द्रमोदिनः विचारानुगुणं कार्यं कुर्वती अस्ति इति। उच्च न्यायालयस्य आदेशानुसारं धारस्थलस्य ऐतिहासिक भोजशालायाः पुरातात्विकं सर्वेक्षणम् अनुक्रमं जायमानम् अस्ति। गतदिने अपि एतस्य भोजशाला परिसरस्य सर्वेक्षणार्थं भारतीय पुरातत्व सर्वेक्षणदलं धारस्थलं प्राप्तवत्। अत्रान्तरे परिसरं परितः सुरक्षायाः सुदृढाः प्रबन्धः। सूचनानुसारं परिसरस्य सर्वेक्षणावधौ विशेषज्ञाधिकारिणां विभिन्नदलानि परिसराभ्यन्तरे स्थापितानां स्तम्भानां शिलालेखानां च परीक्षणं समाचर्य वैज्ञानिकपरीक्षणार्थं प्रारूपं गृह्णन्ति।
अद्य गुड फ्राइडे इति ख्रीष्ट मतावलम्बिनां विशिष्टं दिनमस्ति। एतत् दिनं ख्रीष्ट मतावलम्बिनः शोकदिवसत्वेन परिपालयन्ति अथ गिरिजास्थलेषु विशिष्टां प्रार्थनां समाचरन्ति। प्रतिवर्षम् आचर्यमाणं गुड फ्राइडे इति विशिष्टं दिनं ग्रेट फ्राइडे, ब्लैक फ्राइडे, होली फ्राइडे इति नामभिः अपि प्रसिद्धमस्ति। ज्ञेयं यत् एतस्मिन्नेव दिने ईसा मसीह अर्थात् यीशु इत्येषः भृशं प्रपीड्य शूले आरोपितः आसीत्। IPL इत्याख्यायां क्रिकेट क्रीडा प्रतियोगितायाम् अद्य रॉयल चैलेंजर्स बेंगलुरु इत्येतस्य दलस्य साम्मुख्यं कोलकाता नाइट राइडर्स इत्येतेन दलेन समं भवेत्। दलद्वयम् एव तावत् प्रतियोगितायां स्वकीयं द्वितीयं जयं प्राप्तुं स्यात् प्रतिबद्धम्। ह्यस्तनस्पर्धायां तावत् राजस्थान रॉयल्स इत्येतेन दलेन डेल्ही कैपिटल्स इत्येतत् दलं 12 धावनाङ्कैः पराजितम् आसीत्। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।